नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टदारिद्र्यनाशाय पराय परमात्मने लम्बोदरम् महावीर्यम् नागयज्ञोपशोभितम् अर्धचन्द्रधरम् देवम् विघ्नव्यूहविनाशनम् सर्वसिद्धिप्रदोऽसि त्वम् सिद्धिबुद्धिप्रदो भवः चिन्तितार्थप्रदस्त्वन्तम् सततम् मोदकप्रियः सिन्धोरारुणवस्त्रैश्च पूजितो वरदायकः। इदम् गणपतिस्तोत्रम् यः पठेद्भक्तिमान् नरः तस्य देहम् च गेहम् च स्वयम् लक्ष्मीर्नमुच्यते।